हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य चतुर्थं दिनम्। इदानीं पञ्चमः श्लोकः। भीष्मद्रोणतथा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तककेशवः। अत्र पूर्वतनश्लोके पुनः कृष्णस्तुतिः एव आसीत्। अत्र अस्मिन् श्लोके सम्पूर्ण कुरुक्षेत्रयुद्धं तत्र वर्ण्यते। अत्र कुरुक्षेत्रयुद्धं तत्र उपमेयं भवति। तत्र नदी एतत्तु उपमेयं उपमानं भवति। तत्र नदीरूपेण युद्धप्रसङ्गः तत्र वर्ण्यते इति अत्र विशेषः। अस्तु, इदानीं क्रमशः गच्छामः। प्रथमम् अन्तिमपदात् वयं स्वीकुर्मः। सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। अत्र सा रणनदी पाण्डवैः उत्तीर्णा खलु इति अन्वयः भवितुमर्हति। सा रणनदी पाण्डवैः उत्तीर्णा खलु इति अन्वयः। इत्युक्ते सा रणनदी उत्तीर्णा, कैः उत्तीर्णा, पाण्डवैः उत्तीर्णा. So they have crossed that Rananadi. Khalu, it's just aksheparthe. They have crossed, isn't it, that way. So sa Rananadi पाण्डवैः उत्तीर्णा खलु. पुनः अत्र कैवर्तकः केशवः. अत्र कैवर्तकः इत्युक्ते नौकायाः चालकः इति अर्थः। अत्र नौकायाः चालकः केशवः। अत्र पुनः खलु इत्यस्य अन्वयः अत्रापि भवितुम् अर्हति। कैवर्तकः केशवः खलु, अतः सा रणनदी पाण्डवैः उत्तीर्णा इत्यपि अर्थः भवितुम् अर्हति। ततः अत्र वाक्यद्वयम् अन्ते वर्तते। खलु इत्यस्य अन्वयः उभयत्रापि सङ्गच्छते इति विशेषः अत्र। एतादृशम् अस्माभिः पूर्वमेकवारम् अस्माभिः कुत्रचित् दृष्टं, स्मरन्ति वा इति न जानामि। तत्र एकस्य पदस्य अन्वयः तत्र द्वित्र स्थानयोः तत्र अन्वयः भवितुम् अर्हति इति वयं दृष्टवन्तः। भवन्तः स्मरन्ति वा इति न जानामि, परन्तु नत्वा सरस्वतीम् इत्येतत् तत्र कयोश्चन पदयोः अन्वयः तत्र द्वित्र भवति। स्मरन्ति चेत् चाट् मध्ये प्रेषयन्तु। अस्तु, इदानीम् अन्तिमवाक्यं समाप्तम्। इदानीं रणनद्याः विशेषणानि अत्र बहूनि सन्ति। अत्र भीष्मद्रोणतथा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती वहनी वेलाकुला अश्वत्थामविकर्णघोरमकरा अनन्तरं दुर्योधनावर्तिनी। एतानि सर्वाणि अपि रणनदी इत्यस्य विशेषणानि भवन्ति। क्रमशः वयं पुनः गच्छामः। भीष्मद्रोणौ तटौ यस्याः सा भीष्मद्रोणतटा। अत्र नद्याः विशेषणमिति कारणेन स्त्रीलिङ्गरूपं तटा इति भवति। अत्र पुनः तटशब्दः विशिष्टः। तटः अस्ति, तटा अस्ति, तटी अस्ति, तटम् अस्ति। So you have four forms, all means same. अतः सर्वथा अपि तत्र अन्वयः भवितुम् अर्हति। कथं भीष्मद्रोणौ तटौ यस्याः सा, भीष्मद्रोणौ तटे यस्याः सा, भीष्मद्रोणौ तट्यौ यस्याः सा, भीष्मद्रोणौ तटे यस्याः सा। एवं चतुर्धा तत्र अन्वयः भवितुम् अर्हति। So it means a river which has two banks, and one bank is the Bhishma, the other one is Drona. जयद्रथः जलं यस्याः सा, जयद्रथ जल। आं महोदय, जयद्रथः जलं यस्याः सा। आम्, समीचीनम्। गान्धारनीलोत्पला, गान्धारः नीलोत्पलं यस्याः सा गान्धारनीलोत्पला, समीचीनम्।
अत्र गान्धारः नाम शकुनिः एव तत्र नीलोत्पलरूपेण अस्यां नद्याम् अस्ति इति अर्थः। अत्र नीलोत्पलशब्दस्य विग्रहः कथं भवति? नीलं च तत् उत्पलं च वा महोदय? आम्, प्रसिद्धम् उदाहरणं तत्पुरुषे कर्मधारे। अत्र पाठभेदः अपि वर्तते। गान्धार नीलोपला इति तकाररहितरूपमपि एकं वर्तते। तत्र नीलोपला नाम नीलः उपलः इति तत्र विग्रहवाक्यं भवति। तत्र उपला नाम शिला, नील ब्लैक स्टोन और that's the meaning Nilopala iti bhavati. Shakuni is a blue lotus in that river, or in the other Pathabheda, Shakuni is the black rock in the river. So tatha artha bhavati. नीलशब्दस्य अर्थः द्वयमस्ति। क्वचित् नीलशब्दः ब्लू इत्यस्मिन् अर्थे भवति, क्वचित् तद् कृष्णवर्णार्थे अपि भवति नीलशब्दः। क्वचित् तकारसहितरूपं समीचीनं भासते, यतः तत्र कर्कशव्यञ्जनम् अस्ति इति कारणेन तत्र घोरत्वमपि तत्र भवति इति तकारसहितरूपमपि समीचीनं भवति। परन्तु हौ डु यु से द गान्धारा इस् ए ब्लू लोटस्? सो अत्र वस्तुतः नीलोत्पलं पश्यामः चेत् बहिः आकर्षकं भवति तद्, परन्तु अन्तः सूत्ररूपेण जालरूपेण तत्र नालाः अधिकाः भवन्ति अन्ते, तद् बहिः न दृश्यते। यः कोऽपि तत्र गच्छति चेत् तत्र लग्नः एव भवति, बहिरागन्तुं न शक्नोति। सो इट्स् अ जालम्, इन्सैड् इट्स् अ जालं, बट् औट्सैड् इट् लुक्स् लैक् अ वेरी ब्यूटिफुल् फ्लवर्, बट् इन्सैड् इफ् यु एण्टर् इट्स् वेरी डिफिकल्ट् टु कम् औट्। सो तथा अत्र वर्ण्यते। And Nilopala, it's a straightforward meaning. It's like a black rock which prevents the flow of anything on the river. Anantaram Shalya Grahavati asya vivaranam. Atra kinchit vivaranam bhinnam drishyate. Yatah atra grahaha ityeva tatra crocodile, alligator iti arthah bhavati. Grahavati ityasya nama. Grahaha eva crocodile. Atah Shalyaha eva grahaha iti कर्मधारये भवितुमर्हति। शल्यग्राहः शल्यग्राहः अस्मिन् अस्याः अस्ति इति मतुप्रत्यये शल्यग्राहवती इति स्त्रीलिङ्गरूपम्। अग्रे कृपेण वहनी, तत्र वहनशब्दस्य स्त्रीलिङ्गे वहनी इति रूपं। वहनी नाम वहनम् इत्यर्थः। वहनं नाम प्रवाहः, तत्र जलप्रवाहः। नद्यां यः जलप्रवाहः अस्ति सः जलप्रवाहः वहनम् इति उच्यते। पुनः अत्र स्त्रीलिङ्गे कर्त्रार्थे वहनी इति भवति। वहनस्य कारणम् अथवा वहनं कथं भवति? कृपेण भवति, कृपाचार्येण तद्वहनं भवति। अस्तु, तर्हि अश्वत्थामविकर्णघोरमकरा। अश्वत्थामविकर्णघोरमकरा। अश्वत्थामः विकरणः, अश्वत्थाम च विकरणः च अश्वत्थामविकरणौ। घोरमकरा इति घोरः मकरः। इदानीम् अश्वत्थामविकरणौ घोरमकरौ यस्याः सा। समीचीनं, पर्फेक्ट्। दुर्योधनावर्तिनी प्रयत्नं करोमि वा? अस्तु। दुर्योधनः एव आवर्तिनी यस्यां यस्याः सा। आम्, समीचीनं। दुर्योधनः एव आवर्तनी यस्याः अथवा यस्यां सा। अनन्तरं कर्णेन वेलाकुल। सो वेलाकुल, वेलः नाम तरङ्गः इति अर्थः। वेलैः आकुला नदी वेलाकुल। पुनः कथम् एतत् वेलः कथं भवति? कर्णेन भवति। एतत् वेलाकुला नदी कथम् अभवत्? कर्णेन अभवत्। अतः कर्णः एव तत्र तरङ्गरूपेण कार्यं करोति इति अर्थः तत्र। अतः कर्णेन वेलाकुल। So anything, the vela means anything which comes as a round shaped above the surface. But smaller waves you see like a wave pattern, but a bigger wave when it comes or when it rises above the surface you see like a circle shape. So that's called vela. And just another interesting factor is Velani, you might have heard. Velani is a roller that we use to make chapatis. Okay, that's called Velani because it's a rolls. The same way Velaha means one which
which is in circle shape and which rolls over the surface is Velaha, the Tarangaha. So you hope you can now relate. So here in this shloka, the complete the Rana Nadi is defined. How Goram the Rana Nadi is. So Bhishma Drona Tatha Jayatratha Jala, and like that they define how Goram the Rana Nadi is. So Punaha shloka. Bhishma Drona Tatha Jayatratha Jala Gandhara Nilotpala Shalya Grahavati Krupena Vahani Karnena Velakula Ashwathama Vikarna Ghora Makara Duryodhanavartini Sotirna Khalu Pandavairananadi Kaivartaka Keshavaha. Astu. Thank you all for watching this video online. If there are any questions or clarifications, you can post them on the comment section below. And if you are interested to join the live sessions and if you meet the prerequisites of the course, you can register for the course from the link in the description. If you like this video, please like and share this video with others. And dhanyavadaha vayam punaha vishyamaha.